శ్రీ సంక్షేప రామాయణ ప్రార్థనా శ్లోకములు. విశ్వక్సేన జ్ఞానం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యస్యద్విరదవక్త్రాజ్యాః పారిషజ్యః పరస్యతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. పూజంతం రామ రామేతి మధురం మధురాక్షరం ఆరుహ్య కవితాశాఖాం వందే వాల్మీకికోకిలం. వాల్మీకేర్మునిసింహస్య కవితావనచారిణः శృण्वन् రామకథానాదం కో నయాతి పరాంగతిం. యః పిబన్ సతతం రామచరితామృతసాగరం అతృప్తస్తం మునిం వందే ప్రాచేతనమకల్మషం. ఆంజనేయ ప్రార్థనా. గోష్పదీకృతవారాసిం మశకీకృతరాక్షసం రామాయణ మహామాలారత్నం వందే నీలాత్మజం. అంజనానందనం వీరం జానకీశోకనాశనం కపీశమక్షహంతారం వందే లంకాభయంకరం. ఆమిషీకృతమార్తాండం గోష్పదీకృతసాగరం తృణీకృతదశగ్రీవమాంజనేయం నమామ్యహం. మనోజవం మారుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం. వాతాత్మజం వానరయూధముఖ్యం శ్రీరామదూతం శిరసా నమామి. ఉల్లంఘ్య సింధోస్సలిలం సలీలం యశోకవహ్నిం జనకాత్మజాయాః ఆదాయ తేనైవ దదాహ లంకాం నమామి తం ప్రాంజలిరాంజనేయం. ఆంజనేయమతిపాటలాననం కాంచనాద్రికమనీయ విగ్రహం పారిజాతతరుమూలవాసినం భావయామి పవమాననందనం. యత్ర యత్ర రఘునాథకీర్తనం తత్ర తత్ర కృతమస్తకాంజలిం. బాష్పవారి పరిపూర్ణలోచనం మారుతిం నమత రాక్షసాంతకం. శ్రీరామ ప్రార్థనా. శ్రీరాఘవం దశరథాత్మజమప్రమేయం సీతాపతిం రఘుకులాన్వయరత్నదీపం ఆజానుబాహుమరవిందదలాయతాక్షం రామం నిశాచర వినాశకరం నమామి. నమోస్తు రామాయ సలక్ష్మణాయ దేవ్యై చ తస్యై జనకాత్మజాయై. నమోస్తు రుద్రేంద్రయమానిలేభ్యో నమోస్తు చంద్రార్కమరుద్గణేభ్యః. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. శ్రీ సంక్షేప రామాయణం బాలకాండ. తపస్వాధ్యాయ నిరతం తపస్వీ వాగ్విదాంబరం నారదం పరిపప్రచ్ఛ వాల్మీకి మునిపుంగవం. కోన్వస్మిన్ సాంప్రతం లోకే గుణవాన్ కశ్చ వీర్యవాన్ ధర్మజ్ఞశ్చ కృతజ్ఞశ్చ సత్యవాక్యో దృఢవతః. చారిత్రేణ చ కో యుక్తః సర్వభూతేషు కోహితః. విద్యాన్ కః కః సమర్థశ్చ కశ్చైకప్రియదర్శనः. ఆత్మవాన్ కో జితక్రోధో జ్యుతిమాన్ కో నసూయకः. కస్య బిభ్యతి దేవాశ్చ జాతరోషస్య సంయుగే. ఏతదిచ్ఛామ్యహం శ్రోతుం పరం కౌతూహలం హి మే. మహర్షే త్వం సమర్థోసి జ్ఞాతుమేవం విదం నరం. శ్రుత్వా చైతత్రిలోకజ్ఞో వాల్మీకేః నారదో వచః. శ్రూయతామితి చామంత్ర్య ప్రహృష్టో వాక్యమబ్రవీత్. బహవో దుర్లభాశ్చైవ ये त्वया कीर्तिता गुणाः
मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तश्रूयतां नरा। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुगीवो महाहनुः महोरस्को महेश्वासो गूढशत्रुररिन्दमः आजानुबाहुः सुशिरा सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् सुबलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्ना शुचिः वस्य समाधिमान् प्रजापतिसमः श्रीमान् दाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधु अधीनात्मा विचक्षणः सर्वदा विगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सच्चे धर्म इव परः तामेवं गुणसम्पन्नं रामं सच्चपराक्रमम् अयोध्याकाण्ड ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपति तस्याभिकसंभारान् दृष्ट्या भार्यादकैकयी पूर्वं दत्तवरा देवी वरमेन मया च ता विवासनं च रामस्य भरतस्याभिषेचनं सच्चवचनाद्राजा धर्मपाशेन संयुत विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीर प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहात् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुधर्मयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यदा पारैरनुगतो दूरं पित्रा दशरथे च शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नदीस्थित्या बहूदका चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसदं कृत्वा रममाना वने त्रयः देवगन्धर्वसङ्काशा तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं
मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैः द्विजैः नियुज्यमानो राज्याय नैच्छत् राज्यं महाबल स जगामवनं वीरो रामपादप्रसादक गत्वा तु सुमहात्मानं रामं सच्च पराक्रमम् आयाचद्भ्रातरं राम मार्यभावपुरस्कृत त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् रामोऽपि परमोदार सुमुखः सुमहायशः न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रज स काममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रिय रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः अरण्यकाण्ड प्रविश्य तु महारण्यं रामो राजीवलोचन विरादं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तदा अगस्त्यवचनाश्चैव जग्राहैन्द्रं शरासनं खड्गं च परमप्रीतौ तूणी राक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयो व्यागमन् सर्वे वधायासुररक्षसां स तेषां प्रतिशुस्राव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वद संयति रक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा व्याख्यात् उज्जुक्तान् सर्वरक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसं निजगानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसा निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवदं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमानः सुबहुशो मरीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृच्यतु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीच तस्य श्रमपदं तदा तेन मायाविना दूरमपबाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्या हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापाकुलेन्द्रिय ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमानो वने सीतां रागसं सन्ददर्शः कबन्धं नामरूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुः ददाह स्वर्गतश्च स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवं सोऽभ्यगच्छन् महातेजा शबरीं शत्रुसूदन किष्किन्धाकाण्ड शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाश्चैव सुग्रीवेन
समागतः सुग्रीवाय च तत्सर्वं संसत् रामो महाबलः आदितः तत् यदा वृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकं ततो वानरराजेन वैरानुकदनं प्रति रामायावेदितं सर्वं प्रणयाद् दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति वालिनश्च बलं तत्र कथयायास वानरः सुग्रीवः शङ्कितश्चासीत् नैत्यं वीर्येण राघवे राघवः प्रत्ययार्धं तु दुन्दुभेः कायमुत्तमं धर्मयामास सुग्रीवो महापर्वतसन्निभम् उस्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं बिभेद च पुनः सालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः समः कपिः किष्किन्धां रामसहितो जगाम च गुहां तदा ततो गज्यत् हरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निजगाम हरीश्वरः अनुमान्य तदा तारां सुग्रीवेन समागतः निजगान च तत्रैनं शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षु जनकात्मजाय सुन्दरकाण्ड ततो गृध्रस्य वचनात् सम्पाते हनुमान् बली शतयोजनविस्तीर्णं पुप्लुवे लवनार्णवं तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां जायन्तीम् अशोकवनिकाङ्गतां निवेदयित्वा विज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मद्दयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षं च निष्पिक्ष्य ग्रहणं समुपागमत् शूरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया ततो दग्ध्वा पुरीं लङ्कां ऋते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽधिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयदमेयात्मा दृष्टा सीतेति तत्त्वतः युद्धकाण्ड ततः सुग्रीवसहितो गत्वा तीरं महोदधे समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रः सरितां पति समुद्रवचनश्चैव नलं सेतुमकारयात् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाना सा सीता विवेश ज्वलनं सती ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः
अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यः तदा रामो विस्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन सुहृद्यत भरद्वाजाश्रमं गत्वा रामः सच्च पराक्रमः भरतस्यान्तिकं रामो हनुमन्तं व्यसज्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नगः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टो मुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः उत्तरकाण्ड न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रता न चाग्निजं भयं किञ्चित् नाप्सु मज्जन्ति जन्तवः न वातजं भयं किञ्चित् नापि ज्वरकृतं तदा न चापि क्षुद्भयं तत्र न तस्करभयं तदा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिताः सर्वे यदा कृतयुगे तदा अश्वमेधशतैः इष्ट्वा तदा बहुसुवर्णकैः गवाङ्कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महाशयाः फलश्रुति राजवंशान् शतगुणान् स्थापयिष्यति राघव चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगनः प्रेत्य स्वर्गे महीयते पठन् द्विजो वाक्ष्वस बत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिक्जनः पञ्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीभूत् चतुर्विंशतिसहस्रिकायां संहितायां श्रीमद्बालकाण्डे श्रीरामायण कथा संक्षेपो नाम प्रथमः सर्गः एवमेतत् पुरावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहरत विस्रब्धं बलं विष्णो प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठिता काले वर्षतु पर्जन्य पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु।